प्रधानमंत्री नरेंद्र मोदी अद्य तमिलनाडोः केरलस्य च यात्रायां प्रस्थास्यति। श्रीमोदी चेन्नईनगरे अर्जुन टैंक इति युद्धयानं सैन्यबलाय समर्पयिष्यति। संसदा इषमः जम्मू-कश्मीर पुनर्रचना संशोधन विधेयकं ह्यः अभ्युपगमितं। यद्यपि राज्यसभया विधेयकमिदं पूर्वमेव पारितमस्ति। देशस्य अर्थव्यवस्थायै औद्योगिक गतिविधिभ्यश्च निरन्तरम् उत्तमाः वार्ताः निशम्यन्ते। प्रत्यग्र तथ्यानि प्रतिपादयन्ति यत् देशस्य औद्योगिक उत्पादने डिसेम्बर मासे 1% वृद्धिः सञ्जाता अस्ति। केन्द्रेण प्रोच्यते यत् देशे साम्प्रतं यावत् 92 लक्षाधिकेभ्यः लाभार्थिभ्यः कोविड-19 सूच्यौषध वितरणमस्ति कृतम्। स्वास्थ्य मन्त्रालये संयुक्त सचिवः डॉ मनदीप भण्डारी पत्रकारेभ्यः प्रत्यपादयत् यत् कोविड सूच्यौषधस्य द्वितीयवारं वितरणं पूर्व स्वीकृतेभ्यः जनेभ्यः समारब्धमस्ति। अमेरिका देशस्य पूर्व राष्ट्रपतिः डोनाल्ड ट्रम्पः सीनेट अर्थात् अमेरिकीय संसदा कैपिटल हिल क्षेत्रे सञ्जात हिंसायाः आक्षेपात् विमुक्तः। अभिवादये, अहमस्मि हेमलता। अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणेऽस्मिन्। अथ वार्ताः विस्तृतीकृताः। प्रधानमंत्री नरेंद्र मोदी अद्य चेन्नय्यां विकासस्य परियोजनानां शिलान्यासं करिष्यति। चेन्नय्याः इंडोर स्टेडियम इति प्रांगणे प्रधानमंत्री सैन्यबलाय योद्धयानं सैन्यबलाय समर्पयिष्यति। जनान् अपि संबोधयिष्यति। प्रधानमंत्री नरेंद्र मोदी अद्य तमिलनाडोः केरलस्य च यात्रायां प्रस्थास्यति। श्रीमोदी चेन्नईनगरे अर्जुन टैंक इति युद्धयानं सैन्यबलाय समर्पयिष्यति। योधक टैंक यानमिदं रक्षानुसन्धान विकास संगठनस्य योधक वाहनानुसन्धान विकास प्रतिष्ठानेन सूक्ष्म लघु मध्यम उद्यम मन्त्रालयस्य अन्योद्यमानां सहयोगद्वारा स्वदेशे एव विकसितं निर्मितं चास्ति। श्रीमोदी चेन्नई मेट्रो रेल यानस्य प्रथमचरणस्य विस्तारस्य उद्घाटनमपि करिष्यति। वाशरमेनपेट इत्यतः विम्को नगरपर्यन्तं यात्री सेवापि समारप्स्यते। प्रधानमंत्री चेन्नईतः अत्तिपट्ट क्षेत्रस्य मध्ये चतुर्थ रेल पट्टिकायाः उद्घाटनमपि करिष्यति। प्रधानमंत्री विल्लुपुरम कडलूर मलयादुत्तुरौ तंजावुर मयिलादुत्तुरौ तिरुवरूर स्थानेषु एकपक्षीय रेल पट्टिकानुभागस्य विद्युतीकरणमपि उद्घाटयिष्यति। एतदतिरिच्य प्रधानमंत्री ग्रैंड एनिकट नहर प्रणाल्याः विस्तारस्य नवीनीकरणाधुनिकीकरणस्य कृते आधारशिलामपि संस्थापयिष्यति। असौ मद्रास IIT संस्थानस्य डिस्कवरी परिसरस्य आधारशिलामपि प्रतिष्ठापयिष्यति। प्रधानमंत्री केरल यात्रावसरे भारत पेट्रोलियम निगम लिमिटेड इति समवायस्य प्रोपलीन आधारितां पेट्रो रसायन परियोजनानामपि राष्ट्राय समर्पयिष्यति। श्रीमोदी कोच्चि नगरस्य विलिंगडन द्वीप समूहे रोरो वेसल्स इत्यपि राष्ट्राय समर्पयिष्यति। श्रीमोदी कोच्चि शिपयार्ड लिमिटेड समवाये मरीन इंजीनियरिंग ट्रेनिंग इंस्टीट्यूट इति तटरक्षा अभियांत्रिकी प्रशिक्षण संस्थानस्य विज्ञान सागर इत्यस्यापि उद्घाटनं करिष्यति। एतदतिरिच्य असौ कोच्चि जलपोतपत्तने साउथ कोल बर्थ इत्यस्य पुनर्निर्माणायापि आधारशिलां संस्थापयिष्यति। संसदा ऐषमः जम्मू-कश्मीर पुनर्रचना संशोधन विधेयकं ह्यः अभ्युपगतम्। यद्यपि राज्यसभया विधेयकमिदं पूर्वमेव पारितमस्ति। विधेयके अखिल भारतीय सेवानां कृते अरुणाचल प्रदेश, गोवा, मिजोरम केन्द्रशासित AGM UT कैडर इत्यादिभिः साकं जम्मू-कश्मीर सवर्गस्यापि विलयस्य प्रावधानमस्ति विहितं। विधेयके विहित चर्चायाः प्रत्युत्तरे गृहमन्त्री अमित शाहः प्रत्यपादयत् यत् NDA संयुतेः प्रशासन
आरोहणानन्तरं जम्मूकश्मीरे पञ्चायतीय राजव्यवस्था प्रारब्धा अस्ति। अमुना भणितं यत् जम्मूकश्मीरस्य भूरि नागरिकाः विगत 70 वर्षेभ्यः विद्युत् उत्पादनात् वञ्चिताः आसन्। तेभ्यः विगत 7 मासाभ्यन्तरे एव विद्युत् सुविधा समुत्पादिता अस्ति। श्री शाह प्रावोचत् यत् जम्मूकश्मीरं प्रधानमन्त्रिणः नरेन्द्रमोदिनः शीर्ष प्राथमिकता अस्ति। अस्मिन् केन्द्रशासित प्रदेशे सम्प्रति नैकाः विकासपरियोजनाः समारब्धाः सन्ति। असौ न्यगदत् यत् प्रशासनं जम्मूकश्मीरम् आत्मनिर्भर कर्तुम् इच्छति। जम्मू कश्मीर के उद्योग के लिए सबसे बड़ा हर्डल था, वहां कोई भी उद्योगपति उद्योग लगाना चाहे तो उसको भूमि नहीं मिल सकती थी। धारा 370 हटाई, उसके बाद में जमीन के कानून के हमने परिवर्तन किया और अब ऐसी स्थिति हुई है कि जम्मू कश्मीर के अंदर उद्योग लग पाए। 6 महीने पहले ही हम कानून लाए और अब मिल पाएगी, इसलिए उद्योग भी आएंगे। और उद्योग को आने के लिए सबसे अच्छा प्रोत्साहन पैकेज नरेंद्र मोदी जी की अगुवाई में भारत सरकार लाई है, अप्रूव किया है और जम्मू कश्मीर सरकार ने भी इसको अप्रूव कर दिया है। अर्थव्यवस्था महत्वपूर्ण समये वर्तते। जनैः आशास्यते यत् साधारण वित्त संकल्पना सत्रं ताः अर्थव्यवस्था गताः चिन्ताः अस्य विकास प्रक्रियाम् अग्रे वर्धयिष्यति। संसदि चर्चावसरे विपक्षिभिः भूरि आरोपाः आरोपिताः, किन्तु वित्तमन्त्रिणा तथ्याधारे सर्वे प्रश्नाः प्रत्युत्तरिताः। वित्तमन्त्री निज भाषणे ग्रामवासिभ्यः, निर्धनजनेभ्यः, सर्वसाधारणेभ्यश्च विरचित कल्याण कार्याणां एनडीए संयुतेः प्रशासन द्वारा विहित योजनाः समुपस्थापिताः। निर्मला सीतारमण वर्या विपक्ष पक्षस्य आरोपान् दृढतया प्रत्याख्यातवती। असौ प्रावोचत् यत् प्रशासनं सर्ववर्गेभ्यः कार्यं कुरुते। I think what I want to highlight is, as I said at the beginning, stimulus plus reforms. An opportunity has been taken out of the pandemic situation. A challenging situation of the pandemic did not deter the government, did not deter us from taking up reforms which are going to be necessary for sustaining a long-term growth for this country. देशस्य अर्थव्यवस्थायै औद्योगिक गतिविधिभ्यश्च निरन्तरम् उत्तमाः वार्ताः निशम्यन्ते। प्रत्यग्र तथ्यानि प्रतिपादयन्ति यत् देशस्य औद्योगिक उत्पादने दिसंबर मासे 1% वृद्धिः संजाता अस्ति। अस्याः वृद्धेः मुख्य कारणं विनिर्माण क्षेत्रस्य उत्कृष्ट प्रदर्शनमस्ति। 19-2000 वर्षीय दिसंबर मासे औद्योगिक उत्पादने 0.4% वृद्धिः संजाता आसीत्। शुक्रवासरे प्रख्यापित औद्योगिक उत्पादन सूचकाङ्कस्य तथ्यानाम् अनुसारेण विनिर्माण क्षेत्रस्य उत्पादने 20-2000 वर्षीय दिसंबर मासे 0.6% वृद्धिः जाता। अपरत्र च विद्युत् उत्पादने विगत दिसंबर मासे 0.1% वृद्धिः समङ्किता। केन्द्रेण प्रोच्यते यत् देशे साम्प्रतं यावत् 92 लक्षाधिकेभ्यः लाभार्थिभ्यः कोविड-19 सूच्यौषध वितरणमस्ति कृतम्। स्वास्थ्य मन्त्रालये संयुक्त सचिवः डॉक्टर मनदीप भण्डारी पत्रकारेभ्यः प्रत्यपादयत् यत् कोविड सूच्यौषधस्य द्वितीयवारं वितरणं पूर्व स्वीकृतेभ्यः जनेभ्यः समारब्धमस्ति। अमुना भणितं यत् द्वितीयचरणे अधुना यावत् 68,600 मितेभ्यः स्वास्थ्यकर्मकरेभ्यः कोविड सूच्यौषधमस्ति सम्प्रदत्तम्। युगपदेव सूच्यौषध भण्डारणस्य नयनानयन तन्त्रस्य च सुदृढीकरणमपि कथं विधेयमिति परिचर्चितम्। अमुना उत्तराखण्ड राज्ये जलताण्डवस्य अनन्तरम् अद्य षष्ठे दिवसेऽपि रक्षोद्धारकार्याणि विधीयन्ते। राष्ट्रियापत्प्रबन्धनदलेन तपोवन परियोजनायाः टनल इति भूम्यन्तरे अवरुद्धान् जनान्
सुरक्षितुं प्रयत्नो विधीयते। सहैव बैराज मध्येपि अन्वेषण अभियानमपि प्रारब्धम्। तत्रैव रैणी ग्रामे अन्वेषणाभियानेन साकं वैकल्पिक सेतु निर्माण कार्यमपि प्रचलति। चेन्नई नगरे इंग्लैंड देशस्य दलेन साकं द्वितीय क्रिकेट निकष स्पर्धा श्रृंखलायाः प्रथमदिनस्य क्रीडावसानं यावत् भारतेन 6 क्रीडकानां हानौ 300 धावनाङ्काः सन्ति समर्जिताः। ऋषभ पन्तः 33 धावनाङ्केषु, अक्षर पटेलश्च 5 धावनाङ्केषु क्रीड्यमानौ वर्तेते। रोहित शर्मणा 61 धावनाङ्काः समर्जिताः। अजिंक्य रहाणे 67 धावनाङ्कान् समर्जयत्। चेतेश्वर पुजारा च 21 धावनाङ्कान् व्यरचत्। शुभमान गिलः, विराट कोहली च विनैव धावनाङ्क समर्जन् बहिर्भूतौ। अस्मिन् स्पर्धायां 50% मितया क्षमतया साकं दर्शकाः स्पर्धायाः दर्शनार्थं समनुमताः अवर्तन्त। ध्यानास्पदम् अस्ति यत् चतस्रीणां स्पर्धानां श्रृङ्खलायाम् इंग्लैंड देशीय दलम् 1-0 अङ्कानाम् अन्तरालेन अग्रत्वं भजते। प्रियाः प्रेक्षकाः, वार्तावली इति साप्ताहिक कार्यक्रमस्य पुनः प्रसारणम् अद्य 11 वादने डीडी न्यूज़ वाहिन्या भविष्यति। भक्षितं निर्वमन्ते वा। बाली द्वीपे च यत्र तत्र सर्वत्र अद्यापि हिंदू संस्कृतिः संस्कृतभाषा च अनुस्यूते इव लक्ष्येते। हमारी जो सभ्यता है और विचार है उसमें इतनी शक्ति है कि दुनिया यहाँ झुकेगी, इस तरफ उसका दुनिया का रुझान होगा। वार्ता संस्करणमेतत् सम्पद्यते। अधुना अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।